राष्ट्रीय शिक्षा नीति इति गतवर्षे अस्माभिः भारत सर्वकारस्य सहयोगेन नैकैः विद्वद्भिः सम्भूय काचन शिक्षा नीतिः संरचिता, या च भारतीय संसद अस्माकं कृते अनुमोदिता अस्ति। तत्र अनेके अंशाः विद्यमानाः सन्ति, यान् अंशान् उद्दिश्य इदानीम् अपराजिता शुक्लमहोदयया किञ्चिदेव सूचना दत्ता अस्ति। राष्ट्रीय शिक्षा नीतौ संस्कृतस्य विकासाय अनेके अवसराः दत्ताः। अनेके इति पदस्य अपेक्षया अहं चिन्तयामि अबंडेंट इत्युक्ते अनेके असंख्याकाः अवसराः दत्ताः इति वक्तव्यं भवति। एतदस्माभिः चिन्तनीयम्। शोधछात्राः राष्ट्रीय शिक्षा नीतिं सम्यक् अधीत्य तत्र ये अंशाः सन्ति तान् अंशान् सम्यक् आलोच्य विचिन्त्य स्वीय परिसरेषु ये आचार्याः सन्ति तैः सह एतान् अंशान् आधृत्य चर्चां कुर्युः। तदर्थम् एकेपि प्रकल्पाः सन्ति, तान् प्रकल्पान् ते अवश्यं स्वीकुर्युः इति मनीषया इति उदात्तेन उद्देश्येन इयं चर्चा भवद्भिः प्रकल्पी इति अहं भावयामि। यदि भवतां सर्वेषां पुरस्तात् राष्ट्रीय शिक्षा नीति पुस्तकं यदि अस्ति तर्हि एकवारं अवलोकयन्तु। तत्र संस्कृत भाषायाः संदर्भे, विकास संदर्भे बहुत्र चर्चितमस्ति। कुत्रचित् संस्कृतं संस्कृत भाषात्वेन, कुत्रचित् क्लासिकल लैंग्वेज इत्यादि रूपेण, कुत्रचित् IKS इंडियन नॉलेज सिस्टम्स इति रूपेण, कुत्रचित् संस्कृति परतया कल्चर इति रूपेण, कुत्रचित् वैल्यूज इति रूपेण, कुत्रचित् मैनुस्क्रिप्ट्स तेषां पाण्डुलिपीनां तासां संरक्षणम् इति रूपेण अनेके अवसराः संस्कृत भाषायाः विकासार्थं दत्ताः सन्ति। तत्र अत एव वदामि यत् संस्कृतं भाषात्वेन राष्ट्रीय शिक्षा नीतौ विशेषतया स्वीकृता अस्ति, तथैव क्लासिकल लैंग्वेज रूपेण अपि स्वीकृता अस्ति। इदं प्रथमतया अहम् एतत् सूचयितुम् इच्छामि यत् भवतां समीपे आङ्ग्लपुस्तकमस्ति। आङ्ग्लपुस्तकस्य पृष्ठसङ्ख्या 14 भवन्तः उद्घाटयन्ति चेत् स्पष्टतया लिखितमस्ति, the importance and relevance and beauty of the classical languages and literature of India also cannot be overlooked. अनंतर पृष्ठेषु संस्कृतं क्लासिकल लैंग्वेज रूपेण सांस्कृतिक भाषात्वेन प्रयुक्ता अस्ति। अत्र तु मॉडर्न लैंग्वेज रूपेण अपि प्रयुक्ता अस्ति। वदति यत् an important modern language mentioned in the 8th schedule of the Constitution of India possesses a classical literature that is greater in volume than that of Latin and Greek, and put together containing vast treasures of the mathematics, philosophy, grammar, music, politics, medicine, architecture, metallurgy, drama, poetry, storytelling, and more, known as Sanskrit language systems. संस्कृते कियत् वाङ्मयम् अस्ति, वैज्ञानिकं वाङ्मयं, वैद्यकीयं वाङ्मयं, एवं काव्यशास्त्रीयं वाङ्मयं, बहुधा विस्तृतं वाङ्मयम् अस्माभिः अध्येतव्यं। तदर्थम् अवसराः कल्पनीयाः इति वदति। Sanskrit will thus be offered at all levels of schools and higher education as an important enriching option for students, including as an option in 3 language form. अत्र कश्चन मुख्यः अंशः
राष्ट्रीयशिक्षानीतौ उट्टङ्कितः अस्ति। पेज नंबर 14 चतुर्दशे पुटे यत् 3 लैंग्वेज फार्मूला मध्ये त्रिभाषा सूत्रे यत् सूत्रम् इदानीं विद्यमानं भवति विद्यालयेषु, यद्यपि तस्य महत्त्वं संस्कृतभाषायाः नास्ति तत्र, तथापि आनुषङ्गिकतया संस्कृतभाषायाः अवसरः कल्पितः अध्ययनार्थम्। अतः पूर्वं कोठारी 1967 अनन्तरं 66 मध्ये कोठारी आयोगेन ततः परं त्रिभाषासूत्रं यत् आदृतमासीत् तत्र त्रिभाषासूत्रे मॉडर्न लैंग्वेज रूपेण संस्कृतभाषायाः प्रयोगः कृतः अस्ति। एकेपि संस्कृतभाषाम् अधिजिगांसवः सन्ति, अध्येतुमिच्छन्ति, ते ऐच्छिकरूपेण अध्येतुमर्हन्ति इति तत्र द्वितीय तृतीय भाषात्वेन संस्कृतं तत्र अस्ति। यद्यपि संस्कृतभाषायाः महत्त्वं नास्ति तथापि 1986 एजुकेशन पॉलिसी मध्येपि तदेव त्रिभाषासूत्रम् अनुवर्तितम्। इदानीमपि राष्ट्रीयशिक्षानीतौ इदानीमपि तदेव त्रिभाषासूत्रम् अनुवर्तते। तत्र पुनः तस्य सूत्रस्य उद्घाटनेन तस्य सूत्रस्य परिवर्तनेन अनेकाः समस्याः प्रादुर्भविष्यन्ति इति धिया तत्सूत्रं तैः न स्पृष्टम्। तथापि अत्र राष्ट्रीयशिक्षानीतौ अयम् अंशः स्पष्टतया निरूपितः अस्ति। त्रिभाषासूत्रम् अनुसृत्यैव अस्माभिः संस्कृतं समीचीनतया मॉडर्न लैंग्वेज रूपेण अपि अध्येतुं शक्यते इति। तदत्र अहम् एकं विषयं वक्तुम् इच्छामि। सर्वैः संस्कृत विश्वविद्यालयैः इदानीन्तनकाले भारते विद्यमानैः 17 संस्कृत विश्वविद्यालयैः एका महती समस्या अनुभूयते। सा च समस्या भवति छात्रसंख्यायाः न्यूनता। छात्रसंख्यायाः आधिक्यस्य अभावे न्यूनतायां सत्याम् अनेकाः समस्याः प्रादुर्भवन्ति। छात्रसंख्या न्यूना भवति चेत् विभिन्न शास्त्राणि अध्येतुं छात्राः न सन्ति चेत् एकैकस्मिन् शास्त्रे एकः छात्रः अथवा द्वौ छात्राः छात्रो भवेतां चेत् किं भवति, उद्योगावकाशः न लभ्यते। छात्रसंख्या एव नास्ति चेत् किमर्थम् अत्र पदानि दीयन्ते इति सर्वकारः पृच्छति। अतः तेन कारणेन किं जातं, पदानां न्यूनता भवति, रिसोर्सेस् मानव संसाधनानां न्यूनता भवति। अतः प्रत्येकं विकासात्मकस्य विषयस्य मूलाधारः भवति छात्रसंख्या। विशिष्य विद्याविधाने तत्रापि संस्कृत शिक्षा प्रणाल्यां छात्रसंख्यायाः बहु महत्त्वम् अस्ति। एतद् अस्माभिः अवगन्तव्यम्। तर्हि विश्वविद्यालये छात्राः अधिकाः भवेयुः इत्येतदर्थं किं कार्यम्? एतद् विश्वविद्यालयस्य परिधौ नास्ति खलु इयं समस्या इति अस्माभिः न मन्तव्यम्। यतः यस्मात् स्रोतसः छात्राः आयान्ति तस्स्रोतः अस्माभिः बहु गाम्भीर्येण द्रष्टव्यम्, अध्येतव्यं भवति। विद्यालयात् छात्राः विश्वविद्यालयम् आगच्छन्ति, भवतां प्राक्शास्त्री मध्ये प्रविशन्ति 10वीं कक्षाम् उत्तीर्य, परन्तु विद्यालयात् छात्राः नायान्ति चेत् विश्वविद्यालये संस्कृत छात्राः भवितुं नार्हन्ति। विश्वविद्यालय छात्रसंख्या वर्धनार्थं भूमिका भवति विद्यालये छात्रसंख्यायाः वर्धनम्। तत्र तु त्रिभाषासूत्रम् अनुवर्तते। सर्वेपि आङ्ग्लं पठन्ति, अन्यभाषाः पठन्ति। इदानीं CBSE मध्ये बहुत्र द्विभाषासूत्रमेव अनुवर्तते। तत्र यद्यपि सुप्रीं कोर्ट द्वारा बहुवारम् उक्तं CBSE कृते एतत् न करणीयं, त्रिभाषासूत्रम् अनुवर्तनीयं, परन्तु इदानीमपि CBSE द्वारा द्विभाषासूत्रम् अनुवर्त्यते, तदेव समस्या भवति। अतः विश्वविद्यालयाः स्वीय समस्या, या समस्या प्रमुखा अस्ति छात्र न्यूनता इति, तां समस्यां परिष्कर्तुं विद्यालयैः सम्बन्धं स्थापयेयुः विश्वविद्यालय संस्कृत विश्वविद्यालयाः। तर्हि किं करणीयं?
तर्हि विद्यालयेन सम्बन्ध संस्थापनार्थम् अनेकान् कार्यक्रमान् विश्वविद्यालयः कुर्यात्। अन्या गतिः नास्ति। अतः अस्माभिः किं करणीयम् इत्युक्ते अत्र अहं समस्याद्वयं विवरीतुम् इच्छामि। एकं तु संस्कृतविश्वविद्यालयेषु छात्राणां संख्या न्यूना दृश्यते, तेन अनेकाः समस्याः प्रादुर्भवन्ति इति एका समस्या। द्वितीया समस्या, एकेपि छात्राः आगच्छन्तः सन्ति, ते विभिन्न अनिवार्यकारणैः आगच्छन्ति, यत् अन्यत्र तैः कुत्रापि अड्मिशन् न प्राप्तं, प्रवेशः न प्राप्तः, अथवा दारिद्र्यम् इत्यादि भिन्न भिन्न विषयान् अंशान् आधृत्य संस्कृत विश्वविद्यालयेषु प्रविशन्ति। तर्हि क्वालिटी अपि न्यूना जायमाना अस्ति। ये छात्राः अत्र अध्येतुम् आगच्छन्ति तेषु क्वालिटी अपि न दृश्यते। तर्हि क्वांटिटी समस्या अस्ति, क्वालिटी समस्या अपि अस्ति। अतः उत्तम छात्रसंख्यायाः विकासार्थम् उत्तमानां गुणवतां छात्राणाम् अपि स्वीकरणार्थम् अस्माभिः द्विधा प्रयासः करणीयः। विद्यालयेषु गत्वा तैः सह सम्बन्धः स्थापनीयः। उदाहरणार्थम् अहं वदामि, इदानीं 63 बालकेन्द्राणि अस्माभिः सञ्चाल्यन्ते। बालकेन्द्राणाम् उद्देश्यं किम् इत्युक्ते संस्कृतभाषां प्रति छात्राणाम् आकर्षणं। नाम संस्कृतभाषा माध्यमेन भारतीय सनातन संस्कृतेः मानवीय मूल्यानां छात्रेषु विकासः प्रथमः उद्देशः भवति। माध्यमः भवति संस्कृतभाषा। तर्हि संस्कृतभाषां माध्यमत्वेन स्वीकृत्य प्लेवे मेथड, डायरेक्ट मेथड इत्यादि विभिन्न आधुनिक पद्धतिः, शिक्षण पद्धतिः स्वीकृत्य आलम्ब्य अस्माभिः बालकेन्द्राणि सञ्चाल्यन्ते। इदानीं प्रतिवर्षं 2,500 छात्राः अस्माकं विश्वविद्यालयस्य छात्राध्यापकैः छात्रैः पाठ्यमानाः अस्माकं प्राक्शास्त्रि मध्ये शनैः प्रवेशं लभन्ते। वयं पुस्तकानि रचयामः संस्कृते, तानि पुस्तकानि को वा पठति? अतः अस्माभिः पुस्तकरचनायाः पूर्वं पुस्तक अध्येतॄणां, पुस्तकानां पठितॄणां सर्जनं करणीयम्। एतदेव अप्रोच, अयम् उपागमः अस्माभिः स्वीकरणीयः। तथैव विश्वविद्यालये अपि छात्रसंख्या न्यूना अस्ति इति रोदनं परित्यज्य यस्मात् स्रोतसः छात्राः आगमिष्यन्ति तत् स्रोतः अस्माभिः अध्येतव्यः। अतः विश्वविद्यालयेषु यत्र कुत्र संस्कृतमस्ति अथवा संस्कृतं नास्ति, कम्युनिकेटिव लैंग्वेज, कम्युनिकेटिव स्किल्स, संप्रेषण कौशलानां विकासार्थम् अस्माभिः स्वयं गत्वा विभिन्न कार्यक्रमाः आयोजनीयाः। एवं एतादृश संस्कृत प्रचार विषयकाणि कार्याणि विश्वविद्यालयेन अवश्यं करणीयानि भवन्ति। द्वितीयः विषयः, अनेन इतोपि विश्वविद्यालयः किं कर्तुं शक्नोति? स्वीय संस्कृत छात्राणां वर्धनाय इत्युक्ते भगवद्गीता कंठोपाठ स्पर्धा, योगासन स्पर्धा, एवं पद्य कंठोपाठन स्पर्धा, काव्यपाठ स्पर्धा इत्यादि अनेकाः स्पर्धाः विद्यालयेषु विश्वविद्यालयेन चालनीयाः भवन्ति। इदानीं ग्रामेषु स्वच्छतायाः विश्वविद्यालयस्य सम्बन्धः। एनएसएस किमर्थं विश्वविद्यालये संस्थाप्यते? एनसीसी कार्यक्रमाः किमर्थं विश्वविद्यालयेषु सञ्चाल्यन्ते? समाजोपकारकः सर्वेपि कार्यक्रमाः विश्वविद्यालयेन सञ्चालनीयाः इति विश्वविद्यालय अनुदान आयोगस्य नियमः अस्ति। अतः अस्माभिः एतत् चिन्तनीयम्। विभिन्न स्पर्धात्मकाः कार्यक्रमाः अस्माभिः सञ्चालनीयाः। तथैव एवं कालिदास जयन्ती इत्यादि कार्यक्रमाः समाजेषु अस्माभिः करणीयाः भवन्ति। कालिदास जयन्तीं वयं न जानीमः, गीता जयन्ती विषये समाजः न जानाति, वाल्मीकि जयन्ती विषये न जानाति, तर्हि कः कुर्यात्? संस्कृत विश्वविद्यालयः एतत् कार्यभारं स्वीय स्कन्धयोः ऊढ्वा अवश्यम् एतादृश कार्यक्रमान् समाजे कुर्यात्। अतः न केवलं विद्यालयेषु, समाजे अपि अनेके कार्यक्रमाः विश्वविद्यालयेन करणीयाः। यान् कार्यक्रमान्, येषां कार्यक्रमाणां स्वभावं समाजः न जानाति, तादृशाः अनेके कार्यक्रमाः अस्माभिः सञ्चालनीयाः, येन विश्वविद्यालये, संस्कृत विश्वविद्यालये समाजात् अनेके
जनाः आगच्छेयुः, सम्पर्कं कुर्युः, एवं स्वीय छात्रान् स्वीय अपत्यानि अत्र संस्कृतविश्वविद्यालये अध्येतुं तत्र प्रेषयेयुः। एतद् अस्माभिः करणीयं भवति। अतः यदा भवतां विश्वविद्यालये छात्राः भवन्ति तदानीं कीदृशः विकासः, कीदृश इंडियन नॉलेज सिस्टम्स विषये किं करणीयम् इति विषये भवन्तः चिन्तयितुं शक्नुवन्ति। प्रथमं छात्राः आनेयाः, तदनन्तरं कीदृश पाठ्यक्रमः अस्माभिः करणीयः इति चिन्तनीयम्। एवं विद्यालयस्य पारस्परिक सहयोगार्थम् अनेके कार्यक्रमाः अस्माभिः करणीयाः। विद्यालये एतत् मया क्वांटिटी विषये उक्तं, नाम अधिकाः छात्राः विद्यालयेभ्यः संस्कृत विश्वविद्यालयं प्रति आगत्य विभिन्न शास्त्राणाम् अध्ययनं कुर्युः इति छात्रसंख्या विषये मया उक्तम्। इदानीं क्वालिटी विषये अहं वदामि। ये छात्राः अत्र संस्कृत विश्वविद्यालये अधीयानाः सन्ति विभिन्न विषयाः, तेषु कीदृशं क्वालिटी, कीदृशी गुणवत्ता अस्माभिः दृश्यते, तथा गुणवत्ता अस्माभिः न दृश्यते। प्रायः 100 छात्रेषु 20-30 छात्राः अत्यन्त गुणवन्तः भवन्ति। अन्ये अवशिष्टाः छात्राः अन्यत्र अगतिकगतित्वात् अन्यान्य कारणैः अत्र अन्य पाठ्यक्रमेषु प्रवेशम् अलभमानाः अत्र प्रविशन्तः सन्ति। एतद् अस्माभिः चिन्तनीयम्। तदर्थं यावत्पर्यन्तं संस्कृत विश्वविद्यालयेषु गुणवत्तायुक्ताः सगुणाः छात्राः नागच्छन्ति, क्वालिटी युक्ताः छात्राः नागच्छन्ति, तर्हि संस्कृत विकासः, संस्कृत भाषायां शास्त्राणाम् अध्ययनम् अध्यापनं बहु कष्टकरं भवति। एतद् अस्माभिः चिन्तनीयम्। तदर्थं किं करणीयम् इत्युक्ते, सर्वकारस्य याः पाठ्यपुस्तकरचना समितयः भवन्ति तत्र अवश्यम् अस्माभिः भागग्रहणं कर्तव्यम्। संस्कृत पाठ्यपुस्तकरचना सन्दर्भे अस्माभिः महान् प्रयासः करणीयः। विश्वविद्यालयेनापि पाठ्यपुस्तकानाम् आदर्शत्वं सम्पादनीयम्। आदर्श पाठ्यपुस्तकानि अस्माभिः रचनीयानि सन्ति। एवं एकेपि अध्यापकाः तत्र कार्यं कुर्वाणाः सन्ति विद्यालयेषु संस्कृतस्य एवं इतरभाषाणां, हिंदी भाषा भवतु, तमिळ् भाषा भवतु, तेलुगु भाषा भवतु, भाषाध्यापकाः ये सन्ति तेषां प्रशिक्षणं करणीयम्। तैः सह अस्माकं विश्वविद्यालयस्य यदा सम्बन्धः स्यात् तदर्थम् अस्माभिः प्रयत्नः करणीयः। वयं तत्र गत्वा तेषां कृते ओरिएंटेशन् दद्यामः। ते अत्र आगत्य अस्माकं विश्वविद्यालये ओरिएंटेशन् प्राप्नुयुः, रिफ्रेशर् कोर्स् कुर्युः, वर्कशॉप इत्यादि अस्माभिः सञ्चालनीयं भवति। एवं स्पेशल कोर्सेस् इन् सम्मर्, यदि घर्मकाले विरामः सन्ति विश्वविद्यालयेन स्पेशल कोर्सेस् पाठ्यक्रमाः विद्यालयस्य अध्यापकाः ये सन्ति तेषां कृते अस्माभिः कार्यक्रमाः चालनीयाः। एवं गुणवत्ता विकासार्थं विद्यालयेषु भाषा पाठ्यक्रमाणां गुणवत्तायाः विकासार्थम् अनेके कार्यक्रमाः, अध्यापकानां प्रशिक्षण कार्यक्रमाः भवन्तु अथवा पाठ्यपुस्तकानां निर्माण कार्यक्रमाः भवन्तु, एतत् सर्वं विश्वविद्यालयेन, संस्कृत विश्वविद्यालयेन करणीयं, भाषा विश्वविद्यालयेन करणीयम्। एतदन्तरा एतद् विना संस्कृत विश्वविद्यालये छात्रसंख्यायाः वर्धनं गगनकुसुमायते इति अहं स्पष्टतया वक्तुम् इच्छामि। एवं न केवलं छात्रसंख्या वर्धनं, परन्तु गुणिनां छात्राणां विकासः अपि दुष्करः भवति। यदि एतादृश कार्यक्रमान् वयं कुर्मः तर्हि अवश्यम् अस्माकं संस्कृत विश्वविद्यालयेन एते सर्वेपि कार्यक्रमाः क्रियमाणाः सन्ति। इदानीम् अस्माकं विश्वविद्यालयस्य छात्रस्य संख्या 200-200 अस्ति। अतः एषा संख्या कथं वर्धिता इत्युक्ते अस्माभिः इलेक्ट्रानिक् मीडिया उपयुक्तं, यूट्यूब मीडिया उपयुक्तं, सोशल मीडिया उपयुक्तम्। एवं एतादृशः कार्यक्रमाः अस्माभिः सञ्चालिताः सन्ति। अन्यः विषयः यत्र एतद् लिखितं भवति यत् इंडियन नॉलेज सिस्टम्स, मैथमेटिक्स, आयुर्वेदः, योगः इत्यादि अनेके अंशाः, शास्त्रीयः अंशाः अत्र संस्कृत साहित्ये विद्यमानाः सन्ति। एतेषां विषये समाजः न जानाति। किञ्चित् योग विषये जानाति, परन्तु योगस्य संस्कृतस्य सम्बन्धं समाजः न जानाति। अतः
संस्कृतसाहित्ये ये वैज्ञानिकाः अंशाः सन्ति तान् उद्दिश्य समाजस्य कृते अस्माभिः बोधनार्थम् अनेके प्रयत्नाः करणीयाः। इंडियन नॉलेज सिस्टम्स विषये संस्कृत साहित्ये के वैज्ञानिकाः सन्ति, केचन वैज्ञानिकाः अस्माभिः अत्यन्तं रिलेवेन्स् स्वीकृत्य संगताः विषयाः के सन्ति अस्माभिः विश्वविद्यालयेन संस्कृत विश्वविद्यालयैः अध्यापकैः समाजे बोधनीयः। अस्माभिः गत पञ्चभ्यः वर्षेभ्यः IIT मध्ये तत्र कोर्स् एकं संस्कृत कोर्स् अस्माभिः प्रारब्धमस्ति। एवं एकेपि तत्र तकनीकी विश्वविद्यालयाः सन्ति, टेक्नालजी प्राविधिक महाविद्यालयाः सन्ति, इंजीनियरिंग कॉलेज सन्ति। तत्र IKS विषये इंडियन नॉलेज सिस्टम्स विषये अस्माकं संस्कृत साहित्ये यत् विज्ञानमस्ति तद् विज्ञान विषये अनेके उपन्यासाः अनेकानि भाषणानि अस्माभिः क्रियन्ते। प्रति संवत्सरं प्रति वर्षम् अस्माभिः संस्कृत सप्ताह संदर्भे संस्कृत मास संदर्भे वयम् एतान् सर्वान् अपि कार्यक्रमान् कुर्मः। संस्कृत साहित्ये विज्ञानमस्ति इति को वा अध्येतुं प्रभवति। यावत्पर्यन्तं वयं न कुर्मः, न एतत् प्रयत्नं न कुर्मः चेत् समाजः ज्ञातुं न भवति। अतः IKS इंडियन नॉलेज सिस्टम्स विषये संस्कृत विश्वविद्यालयः एव स्पर्धयोः एतत् प्रचारभारम् ऊढ्वा अनेके प्रचाराः कार्यक्रमाः अस्माभिः करणीयाः भवन्ति। विषयः यदि भवन्तः 20तमे पृष्ठे अवलोकयन्ति तत्र विशेषतया अस्ति शिक्षकाणां विषये। Teachers truly shape the future of our children and therefore the future of our nation. It is because of this noblest role that the teacher in India was the most respected member of society. Only the very best and most learned became teachers. Society gave teachers or gurus what they need to pass on their knowledge, skills and ethics optimally to students. The quality of teacher education, recruitment, development, service conditions and empowerment of teachers is not where it should be. इति तत्र अस्ति। संस्कृत विश्वविद्यालयाः भाषा शिक्षकाणां विशिष्य संस्कृत शिक्षकाणां गुणवत्ता विकासार्थं निरंतर कार्यक्रमान् कुर्वन्ति। एतदर्थं राष्ट्रीय संस्कृत संस्थानं नाम इदानीं सेंट्रल संस्कृत यूनिवर्सिटी भवतु अथवा अस्माकं एकेपि संस्कृत विश्वविद्यालयः भारते विद्यमानाः सन्ति। शिक्षकाणां गुणवत्ता विषये यदि नैर्भर्यं न स्वीकुर्वन्ति, उत्तरदायित्वं न स्वीकुर्वन्ति तर्हि भवतां विश्वविद्यालयेषु अपि उत्तम संस्कृत शिक्षकाः आगन्तुं न प्रभवन्ति। एतद् अस्माभिः अवगन्तव्यम्। यदि यावत्पर्यन्तम् उत्तम शिक्षकाः न भवन्ति तर्हि ते उत्तम शिक्षकाः कथम् उत्तमान् छात्रान् उत्पादयितुं शक्नुवन्ति। सगुणाः उत्तमाः शास्त्रज्ञाः शिक्षकाः अपेक्षन्ते। तदर्थम् अस्माभिः प्रयासः करणीयः। अस्माभिः ऐषमः गुरुकुलं स्थापितं। गुरुकुले इदानीम् उपदशाः छात्राः अद्वैतशास्त्रम् अधीयानाः सन्ति। ते डिस्टेंस एजुकेशन मध्ये परीक्षाः लिखन्ति, एवं शास्त्रं गुरुकुलपद्धत्या पठन्ति। यदि तादृशरूपेण इदानीं तेनाली परीक्षाः ते उत्तीर्य समागताः सन्ति तर्हि अहं तत्र टाइम टेबल नास्ति, सेमिस्टर सिस्टम नास्ति, किमपि नास्ति, परन्तु विश्वविद्यालयेन गुरुकुलपद्धत्या अनेके छात्राः पाठ्यन्ते अद्वैतशास्त्रं, तदनन्तरं न्यायशास्त्रम्, इतः परं व्याकरणशास्त्रम् अस्माभिः अग्रे अध्यापनार्थम् उपकल्प्यते। तर्हि एतादृशाः गुणवत्तायुक्ताः छात्राः शास्त्रज्ञाः भवन्ति चेत् अग्रे एते एव विश्वविद्यालयेषु अध्यापकत्वेन प्रविश्य शास्त्रं बोधयन्ति चेत् शास्त्रस्य विकासः भवति, छात्राणां गुणवत्तायाः विकासः। अतः शिक्षकाणां गुणवत्ता विषये विशेष ध्यानम् अस्माभिः देयम्। राष्ट्रीय संस्कृत संस्थानम् इदानीं सेंट्रल यूनिवर्सिटी भवतु, लाल बहादुर शास्त्री भवतु, तिरुपति राष्ट्रीय संस्कृत विश्वविद्यालय, सर्वत्र शिक्षाशास्त्रमस्ति। तर्हि शिक्षाशास्त्रे कीदृशः पाठ्यक्रमः अस्ति,
तस्य पाठ्यक्रमस्य बोधनार्थम् अनेके प्रयत्नः अस्माभिः विशेषपरिवर्तनं कृत्वा अस्माभिः बोधनं करणीयं। तर्हि शिक्षाशास्त्रविभागस्य एतद् उत्तरदायित्वमस्ति। यत् न केवलं संस्कृतशिक्षकाणां परन्तु भाषाशिक्षकाणाम् अपि इन् सर्विस् टीचर्स् ये सेवमानाः सन्ति तेषां शिक्षकाणां प्रशिक्षण उत्तरदायित्वम् अस्माभिः वोढव्यम्। अतः एकेपि संस्कृतशिक्षकाः इदानीं विद्यालयेषु कार्यं कुर्वाणाः सन्ति तेषां रिफ्रेशर् कोर्स् अस्माभिः करणीयं, तेषाम् ओरियेण्टेशन् अस्माभिः देयं, तेषां कृते विभिन्नविषयेषु प्रशिक्षणं देयं भवति। उदाहरणार्थं कथं श्रव्यदृश्य उपकरणानि निर्मातव्यानि इति विषये संस्कृतविषये विद्यालये उत्तरदायित्वं स्वीकुर्यात्। तेन विद्यालयीयानाम् अध्यापकानां संस्कृतविश्वविद्यालयस्य सम्बन्धः यदा अधिकतया भवति तद्वारा वयं संस्कृतभाषायाः बोधनविषये बेसिक् व्याकरणं नाम मूलभूत व्याकरणं फंक्षनल् व्याकरणं वयं बोधयितुं प्रभवामः। अनेक कार्य वर्क्शाप्स् वयं स्थापयितुं शक्नुमः, रिफ्रेशर् कोर्स् स्थापयितुं शक्नुमः। विभिन्न कार्यक्रमैः अस्माभिः विद्यालयानां शिक्षकाणां गुणवत्ता निर्माणार्थं विशेषप्रयत्नः करणीयः। यावत्पर्यन्तं विद्यालयेषु शिक्षकाः उत्तमाः न भवन्ति ते विषयबोधने, विषय अवगाहने, विषयपाण्डित्ये अधिकारे, विषयबोधनेपि नाम कंटेंट मध्ये एवं मेथडोलॉजी मध्ये एवं द्विधा ते उत्तमाः न भवन्ति तर्हि तादृशैः सामान्यैः अध्यापकैः बोधिताः छात्राः सामान्याः एव भवन्ति। यादृशं बीजम् उप्यते अस्माभिः तादृशः एव वृक्षः आयाति। यदि नीपस्य बीजं उक्त्वा वयम् आम्रफलम् आम्रवृक्षः आगच्छेत् आम्रफलं दद्यात् चेत् भवितुं नार्हति। अतः विशेषरूपेण अस्माभिः एतत् चिन्तनीयं भवति। अन्यः तृतीयः अंशः मया अत्र वक्तव्यः विचारणीयः पेज नंबर 36 मध्ये भवन्तः एकवारं पश्यन्तु। टुवर्ड्स ए मोर होलिस्टिक एंड मल्टीडिसिप्लिनरी एजुकेशन, विशेषतया संस्कृत विश्वविद्यालयः समाजात् पृथक् न तिष्ठेत्। इंटीग्रेटेड एजुकेशन अवश्यं तस्याः शिक्षायाः बोधनार्थं पर्याप्त अवसरान् कल्पयेत्। वदति India has a long tradition of holistic and multidisciplinary learning from universities such as Takshashila and Nalanda. The extensive literatures of India combining subjects across fields. Ancient Indian literary works such as Banabhatta's Kadambari described a good education, knowledge of 64 kalas of arts, and among these 64 arts were not only subjects such as singing and painting, but also scientific fields, chemistry, mathematics, vocational fields such as carpentry, clothmaking, professional fields such as medicine and engineering, even soft skills such as communication, discussion and debate. Ita sarvam asmami karani. Multidisciplinary, holistic शिक्षा यथा अस्माभिः दीयेत तथा प्रयत्नः करणीयः। अत्र प्रथमः अंशः भवति एकेपि शास्त्रविषयाः अस्माभिः बोध्यन्ते तत्र अस्माभिः इंटरडिसिप्लिनरी विषयाः योजनीयाः। तर्कशास्त्रम् अस्माभिः न्यायशास्त्रम् अध्याप्यते तर्हि इदानीं यत् इंडियन जूरिस्प्रुडेन्स् अस्ति अस्माकं धर्मशास्त्रेषु गृह्यसूत्रेषु धर्मसूत्रेषु मनुस्मृतौ एवं आचार संहितायाः विषये एकेपि अंशाः ते अंशाः अस्माभिः ते अंशाः अस्मदीयाः सन्ति, अस्माभिः बोधनीयाः। अतः द्वयोः विषयोः सामञ्जस्यं यदि भारतीय गणित शास्त्रेण योजनं संबंधः स्थापनीयः। अवश्यं छात्राः अस्माकं भारतीय गणित शास्त्रं जानीयुः। एवं ज्योतिषशास्त्रेण आधुनिक ज्योतिषशास्त्रस्य खगोलशास्त्रस्य यत् एस्ट्रोनॉमी अस्माभिः पाठ्यते
तर्हि आधुनिक खगोलशास्त्रेण अस्माभिः योजनं संयोजनं करणीयं भवति। तथा इंटर डिसिप्लिनरी विषये अस्माभिः सम्बन्धः स्थापनीयः। योगः इत्यस्ति, सर्वत्र इदानीं योगशिक्षकाः सन्ति। संस्कृतविश्वविद्यालयेषु योगविभागः उद्घाटितः अस्ति। योगविभागेन सह पाठ्यक्रमे सैकालजि अस्माभिः योजनीयं। किमर्थम् इत्युक्ते योगः योगशास्त्रं यदि प्राक्टिकल सैकालजि भवति तर्हि प्राक्टिकल सैकालजि अस्माभिः योजनीयम्। उदाहरणार्थं वदामि, योगे योगश्चित्तवृत्तिनिरोधः अस्ति। चित्तवृत्तेः निरोधः, चित्तं नाम मनः इति। तर्हि मनसः निरोधार्थं योगः योगस्य उद्भवः जातः। तर्हि आधुनिकमनोविज्ञाने मनः किम् इति नास्ति। मनस्तत्त्वमेव तैः न स्वीकृतं। तैः न आत्मा स्वीकृतः न मनः स्वीकृतं। तर्हि मनः अस्वीकृत्य, आत्मानम् अस्वीकृत्य व्यवहारं कथं ते नियन्तुम् इच्छन्ति। अतः अस्माभिः इंटरडिसिप्लिनरी योजनं करणीयं भवति। तत्र ते न स्वीकुर्वन्ति, अतः तत्र समस्याः अधिकाः सन्ति। वयं स्वीकुर्मः। मन एव मनुष्याणां कारणं बन्धमोक्षयोः, मन एव सर्व विषयाणां सर्व समस्यानां कारणं भवति इति द्वयोः योगशास्त्रस्य मनोविज्ञानस्य च सम्बन्धम् एवं साम्यं वैषम्यं संस्थाप्य अस्माभिः पाठयितुं शक्यते। न केवलं तत्, संस्कृतं साहित्यम् एवं संगीतं त्रयाणाम् अस्माभिः विशेषतया संयोजनं करणीयम्। संगीतमपि साहित्यं सरस्वत्या स्तनद्वयम् एकम् आपादमधुरम् अन्यद् आलोचनामृतम् इति उच्यते। तर्हि संस्कृत विश्वविद्यालयेषु संगीत विभागः अवश्यं स्यात्। उदाहरणार्थं वदामि, लीलाशुकस्य कृष्णकर्णामृतम् अस्ति। तत्र ये श्लोकाः श्लोकद्वारा लीलाशुकेन कृष्णस्य बाललीलाः वर्णिताः, तान् श्लोकान् यदि कश्चन संगीतज्ञः सम्यक् गायति तर्हि कीदृशं सुन्दरं वातावरणं निर्मितं भवति। अतः अस्माभिः गतवर्षे संगीत विभागः अत्र स्थापितः अस्ति। तर्हि ए ग्रेड आर्टिस्ट कलाकारः अत्र नियुक्ताः सन्ति। अतः अन्ततो गत्वा राष्ट्रीय शिक्षा नीतौ किमस्ति इत्युक्ते, ये विषयाः पाठ्यन्ते तेषां विषयाणां, प्राचीन विषयाणां आधुनिक विषयैः सह संयोजनं। यत्र यत्र सामञ्जस्यम् अस्माभिः स्थापयितुं शक्यते तत्र तत्र सामञ्जस्यं स्थापनीयम्। शिल्पं स्यात्, संगीतं स्यात्, कला स्यात्, सर्वमपि संस्कृत विश्वविद्यालये स्यात्। संस्कृत विश्वविद्यालयः एकाकी रूपेण कार्यं न कुर्यात्, समाजेन सह सम्बन्धं संस्थाप्य कार्यं कुर्यात्। नो चेत् संस्कृत विश्वविद्यालयस्य अस्तित्वमेव नास्ति। इतः परं बहु कष्टं भविष्यति। संस्कृत विश्वविद्यालयस्य फंडिंग अपि बहु कष्टं भविष्यति इतः परम्। अतः संस्कृत विश्वविद्यालयाः सर्वदा समाजेन सम्बन्धं स्थापयितुं यदि प्रयत्नः इत्युक्ते कः इत्युक्ते, ईदृश आधुनिक विषयाणां समायोजनेन यदि संस्कृत विश्वविद्यालयाः अग्रे गच्छन्ति तर्हि अवश्यम् अस्माकं विश्वविद्यालयानां विकासः जायमानः अवश्यं भविष्यति इति चिन्तयामि। अन्यः विषयः भवति यत् फ्लेक्सिबल करिकुलर स्ट्रक्चर इति विषयः अस्ति। पेज नंबर 37 यदि भवन्तः पश्यन्तु, मल्टी एग्जिट मल्टी एंट्री इत्यस्ति। शनैः शनैः अस्माभिः राष्ट्रीय शिक्षा नीतौ यत् प्रावधानं कृतमस्ति तत् अस्माभिः संयोजनीयम्। इदानीं 4 years डिग्री कोर्स नाम वर्षत्रयस्य शास्त्री पाठ्यक्रमः अस्ति। वर्षचतुष्टयं संस्थाप्य तत्र ये यश्च पाठ्यक्रमः उपकल्पितः अस्ति तस्य आधुनिकविषयैः संयोजनं कृत्वा यथा यत्र यत्र यत् कर्तुं शक्यते तदेव, यत्र कर्तुं संयोजनं कर्तुं न शक्यते तत्र न करणीयमेव। समग्र शास्त्रस्य परिवर्तनं करणीयमिति अहं न वदामि, कदापि तथा न करणीयम्। शास्त्रं संस्कृत भाषा अस्माकं स्वत्वं भवति। अस्माकं स्वत्वं संरक्षन्तः एव वयं किंचित किंचित परिवर्तनं वयं कुर्मः चेत् अस्माकं विकासः अवश्यं भविष्यति। ऐषमः अस्माभिः 4 years डिग्री संस्थाप्यते, प्रारभ्यते। चतुर्वर्ष पाठ्यक्रम अनन्तरं शास्त्री कोर्स अनन्तरं 1 वर्षं सः आचार्यकक्षायाम् अधीत्य ततः परं
सा PhD कर्तुं शक्नोति। एषः प्रकल्पः राष्ट्रीयशिक्षानीतौ दत्तः अस्ति। शनैः शनैः अस्माभिः संस्कृतविश्वविद्यालयैः राष्ट्रीयशिक्षानीतेः प्रारम्भः करणीयः। मानितविश्वविद्यालयस्य बोर्ड आसीत्, तत् बोर्ड इदानीं केन्द्रीयविश्वविद्यालयेन परिवर्त्यते चेत् तेन नालम्। अस्माभिः तदनुसारम् अवश्यं राष्ट्रीयशिक्षानीतेः प्रयोगः करणीयः, नो चेत् इतः परं फंडिंग विषये बहु काठिन्यं भवति इति अहं चिन्तयामि। अतः शनैः शनैः नाम अधिकसमस्याः अपि अस्माभिः नाह्वातव्याः। मल्टी डिसिप्लिनरी इंटर डिसिप्लिनरी इत्यादि विषये नाम इदानीं मया यत् उदाहरणं दत्तं तद् उदाहरण अनुसारं विभिन्न शास्त्रेषु किञ्चित् किञ्चित् 20% 10% इंटर डिसिप्लिनरी आधुनिक विषयान् संयोज्य अस्माभिः BOS कृत्वा अत्र विषयाः परिवर्तनीयाः, पाठ्यक्रमाः संरचनीयाः। शनैः शनैः अस्माभिः एतत् फ्लेक्सिबल करिकुलर स्ट्रक्चर विषये अस्माभिः चिन्तनं करणीयम्। ऐषमः अस्माकं विश्वविद्यालयेन 4 years डिग्री संस्थाप्यते, ततः परम् एकं वर्षं आचार्यकक्षायाः भवति, ततः परं सा PhD कर्तुं शक्नोति। अतः सर्वमपि परिवर्त्य बहु समस्याः समाहूय अस्माभिः प्रयत्नः न करणीयः, परन्तु शनैः शनैः अस्माभिः परिवर्तनं करणीयमेव। यदि संस्कृतविश्वविद्यालयानां भविष्ये अस्तित्वम् अपेक्षते तर्हि राष्ट्रीयशिक्षानीतेः तत्र क्रियान्वयनमन्तरा कापि गतिः नास्ति, तदस्माभिः चिन्तनीयम्। एतत् विशेषतया अहं वक्तुम् इच्छामि। अन्यं विषयम् अहम् अत्र उपस्थापयितुम् इच्छामि यत् संस्कृत यूनिवर्सिटीस् विषये बहु समीचीनतया पेज नंबर 55 55तमे पृष्ठे स्पष्टतया लिखितं भवति। पार्थक्येन संस्कृतं न पाठनीयं, विषयान्तरैः संयोज्य अस्माभिः संस्कृतं पाठनीयम्। उदाहरणार्थं मैथमेटिक्स, एस्ट्रोनॉमी, फिलॉसफी, लिंग्विस्टिक्स इत्यादि विषयाः योजनीयाः। Thus, in consonance with the rest of the policy, Sanskrit universities too will move towards becoming large multidisciplinary institutions of higher learning. Department interdisciplinary research on Sanskrit and established strengthened across the new multidisciplinary higher education system. Sanskrit will become a natural part of holistic multidisciplinary higher education if a student so chooses. Sanskrit teachers in large numbers will be professionalized across the country in mission mode through offering of 4-year integrated multidisciplinary B.Ed, dual degrees in education and Sanskrit. इति विशेषतया अत्र वर्णितमस्ति। अयं विषयः मया पूर्वमेव प्रपञ्चितः अस्ति। एतद् विषये संस्कृतविश्वविद्यालयैः विशेषतया ऐकमत्येन सम्भूय अध्ययनं कर्तव्यं, प्रकल्पाः स्वीकरणीयाः। अन्यम् अंशम् अत्र अहं किञ्चित् उदाहृत्य अंशद्वयम् उदाहृत्य अहं विरमामि। एकः अंशः टेक्नालजी उपयोगः अस्ति। टेक्नालजी प्रयोगः अस्माभिः अवश्यं करणीयः। एतदर्थं धनव्ययः करणीयः, एतदर्थं पाठ्यक्रमाः संरच्याः। विशिष्य पाठ्यक्रमाणां संरचने अस्माकं मनोविज्ञानम् अवश्यं सम्यक् स्यात्। ये अधीयानाः छात्राः सन्ति समग्रे विश्वे तेषाम् आवश्यकताः काः, तेषां योग्यताः काः, तेषाम् अवसराः के इति विचिन्त्य तदनुकूलतया अस्माभिः पाठ्यक्रमः चिन्तनीयः, रचनीयः, तथैव पाठनीयः। एतदर्थम् अस्माभिः अध्यापकाः सन्नद्धीकर्तव्याः, पाठ्यक्रमाः सन्नद्धीकर्तव्याः। टेक्नालजी मध्ये समीचीनतया तत्र विशेष अधिकारः अस्माभिः सम्पादनीयः। अन्यम् अन्तिमं विषयमहम् उक्त्वा विरमामि यत् पाण्डुलिपयः तालपत्रग्रन्थानाम् आविष्करणम् अस्माभिः करणीयं। प्रायः एकेन सर्वेक्षणेन एवम् उक्तमस्ति 50 lakhs पाण्डुलिपयः, 50 लाख संख्यात्मिकाः पाण्डुलिपयः तालपत्रग्रन्थाः अस्माकं भारते सन्ति। येषां
तत्र एडिटिंग न जातं, सम्पादनं न जातं। तत्र कति विज्ञानग्रन्थाः स्युः। एतद्विषये अस्माभिः विशेष ध्यानं दातव्यं। संस्कृतविश्वविद्यालयाः ताळपत्रग्रन्थानां विषये प्रयत्नं न कुर्वन्ति, सम्पादनं न कुर्वन्ति, तर्हि को वा विश्वविद्यालयः कुर्यात्? एतद् अस्माकं हेरिटेज् अस्ति, एतद् अस्माकं एतदस्ति, सम्पदस्ति। तत् सम्पदः विनियोगः अस्माभिः करणीयः। तदर्थम् अस्माभिः ते सर्वेपि ताळपत्रग्रन्थाः अस्माभिः चिन्तनीयः। म्यानुस्क्रिप्टालजि विषये अस्माभिः अध्यापनं करणीयम्। प्रत्येकं शोधछात्रस्य कृते, आचार्य अन्तिमछात्रस्य कृते एकः ताळपत्रग्रन्थः देयः, तस्य सम्पादनं भवता अनिवार्यतया करणीयम् इति अस्माभिः अनिवार्यतया क्रियते। शनैः प्रतिवर्षं यदि 100 ताळपत्रग्रन्थाः अपि यदि सम्पाद्यन्ते, तर्हि प्रतिवर्षं एकैकेन संस्कृतविश्वविद्यालयेन सहस्रशः ताळपत्रग्रन्थाः सम्पाद्यन्ते। तत्र यद् विज्ञानमस्ति, यत् वाङ्मयमस्ति, समाजस्य कृते देयं तत्सर्वं बहिरायाति। अतः राष्ट्रीयशिक्षानीतिः एतान् अनेकान् असङ्ख्याकान् अबण्डेण्ट् आपर्चुनिटीस्, असङ्ख्याकान् अवसरान् कल्पयति। यदि राष्ट्रीयशिक्षानीतेः अनुप्रयोगार्थं वयम् इदानीमेव पदानि पुरतः न स्थापयामः चेत् वयं पृष्ठतो गच्छामः। इदानीं UGC द्वारा अपि पत्रम् आगतं, मल्टी डिसिप्लिनरी होलिस्टिक अप्रोच द्वारा भवद्भिः तत्र राष्ट्रीयशिक्षानीतेः क्रियान्वयनं करणीयमिति।